ओम श्री परमात्मने नमः। अथ अष्टादशोऽध्यायः मुख्य संन्यास योग। अर्जुनोवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च हृषीकेश पृथक् केशिनिषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणः। त्याज्यं दोषवदेत्येके कर्म प्राहुर्मनीषिणः यज्ञदानः तपः कर्म न त्याज्यमिति चापरे। निश्चयं शृणु मे तत्र त्यागे भरसत्तमं त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। यज्ञदान तपः कर्म न त्याज्यं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणाम्। एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं कर्मतमुत्तमम्। नियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहात्तस्य परित्यागस्तामसः परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेन् सकृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः। नद्दिष्टकुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः। न हि देहभृतं शक्यं त्यक्तुं कर्मण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते। अनिष्टमिष्टमिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिना प्रत्य न तु सन्न्यासिनां क्वचित्। पञ्चेतानि महाबाहो कारणानि निबोध मे सांख्यकृतान्त्यप्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानं तथा कर्ता करणं च पृथग्विधम् विविधास्य पृथक् चेष्टा दैवं चैवात्र पञ्चमम्। शरीरवाङ्मनोभिः यत्कर्म प्रारभते नरः नार्यं वा विपरीतं वा पञ्चेते तस्य हेतवः। तत्रैव सति कर्तारम् आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वान् न स पश्यति दुर्मतिः। यस्य नाहं कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि सैमं लोकान् न हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्मचोदना करणं कर्मकर्तृ त्रिविधा कर्मसङ्ग्रह। ज्ञानं कर्म च कर्ता च त्रिविधैव गुणभेदतः। पृच्यते गुणसङ्ख्याने यथावशृणुतान्यपि सर्वभूतेषु जैनेकं भावमव्यमीक्ष्यते। अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। पृथक्त्वेन तु यज्ज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम्। यत्तु कृष्णं वदेकस्मिन् कार्ये शक्तं अहेतुकम् अतत्त्वर्थवदल्पं च तत्तामसमुदाहृतम्। नियतं सङ्गरहितं रागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत् सात्विकमुच्यते। यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम्। अनुबन्धं ख्यं हिंसाम् अनवेक्ष्य च पौरुषं मोहादारभ्यते कर्म यत्ततामसमुच्यते। मुक्तसङ्गो अनङ्गवादी धृत्युत्साहः समन्वितः सिद्ध्यसिद्ध्यो निर्विकारः कर्ता सत्येकमुच्यते। रागी कर्मफलप्रेप्सु लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः। अयुक्तः प्रकृतः स्तब्धः शठो नैष्कृतिकोलशः विषादी दीर्घसूत्री च कर्ता तामसोच्यते। बुद्धिर्भेदं धृतेश्चैव गुणतत्त्रिविधं शृणु पृच्छ्यमानमशेषेण पृथक्त्वेन धनञ्जय। प्रवृत्तिं च निवृत्तिं च कार्यकार्ये
भयावहें बंधं मुख्यं च जावेत्ति बुद्धि सा पार्थ सात्विकी जया धर्मम् अधर्मं च कार्यं चाकार्यमेव च अयथावत् प्रजानाति बुद्धि सा पार्थ राजसी अधर्मं धर्ममिति जा मन्यते तमसावृता सर्वार्थान् विपरीतं स बुद्धि सा पार्थ तामसी धृत्या जया धारयते मनः प्राणेन्द्रियक्रियः योगेन व्यभिचारिण्य धृति सा पार्थ सात्विकी जया तु धर्मकामार्थं धृत्या धारयते अर्जुन प्रसंगेन फलाकांक्षी धृति सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृति सा पार्थ तामसी सुखं तिदानीं त्रिविधं शृणु मे भरतर्षभम् अभ्यासाद् रमते यत्र दुःखान्तं न निगच्छति यतदग्रे विषामीव परिणामे अमृतपम् तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धि प्रसादजम् विषयेन्द्रियसंयोगान् यतदग्रे अमृतपम् परिणामे विषामीव तत्सुखं राजसंस्मृतम् यदग्रे चानुबन्धे च सुखं मोहनम् आत्मनः निद्रालास्य प्रमोदत्थं तत्तामसम् उदाहृतम् न तदस्थि पृथिव्यां वा देवी देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिः गुणैः ब्राह्मणक्षत्रियवेषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैः गुणैः शमोदमस्तपशोचं क्षान्तिरार्जवमेव च ज्ञानविज्ञानमस्तिक्यं ब्रह्मकर्म स्वभावजम् शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वरभावस्य क्षत्रं कर्म स्वभावजं ऋषिगोरक्षवाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्मनिरतं सिद्धिं यथा विन्दति तच्छृणु यतः प्रब्रूतिभूतानां येन सर्वमिदं ततं स्वकर्मणा तमर्भ्यर्च सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मविगुणः परधर्मास्वनुष्ठितान् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषं सहजं कर्म कौन्तेय सदोषमपि न त्यजेन् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृह नष्कर्म सिद्धिं परमं संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठाज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषो विदश्य च विविक्तसेवी लघ्वासी जतवाङ्काय मानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममो शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षते क्षमः सर्वेषु भूतेषु मद्भक्तिं लभते परं भक्त्या मामभिजानाति यावान् यच्चास्मि तत्त्वतः ततो मां तत्ततो ज्ञात्वा विशते तदनन्तरम् सर्वकर्मण्यपि सदा कुर्वाणो मद्विपाश्रयः मत्प्रसादात्मवाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चेतः सततं भव मच्चेतः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ तत्त्वमहङ्कार न सृष्यसि विनङ्क्ष्यसि यदहङ्कारमाश्रित्य न जुच्छ इति मन्यसे मिथ्येष व्यवसायस्ते प्रकृतिस्त्वं निजुह्यते स्वभावजेन कौन्तेय निबद्धः स्वेन कर्मणा
कर्तुं नेच्छसि जन्मोहात् करिष्यस्यवशोऽपि तन् ईश्वरः सर्वभूतानां हृदये अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमख्यातं गुह्यात् गुह्यतरं मया विमृशै तदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचम् इष्टोऽसि मे दृढोऽमीति ततो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तो मज्जाजी मां नमस्कुरु मामे वैश्यस्य सत्यं ते प्रतिजाने प्रियोषि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न च शुश्रूषवे वाच्यं न च मां योऽभ्यसूयति जैमं परमं गुह्यं मद्भक्ते सुभिधास्यति भक्तिं मयि परां कृत्वा मामेव शस्य संशयः न च तस्मान् मनुष्येषु कस्मिन्मे प्रियकृत्तमः भविता न च मे तस्माद् अन्यः प्रियोतरो भुवि अध्यस्यते च जैमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामीति मे मतिः श्रद्धावान् न सूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणम् कस्येतश्रुतं पार्थं त्वयाग्रेण चेतसा कश्चिदज्ञानसम्मोहप्रनष्टस्ते धनञ्जय अर्जुनोवाच नष्टो मोहः स्मृतिर्लब्धा त्वत्प्रसादान् मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यं वासुदेवस्य पार्थस्य च महात्मनः संवादमिमं श्रोषम् अद्भुतं रोमहर्षणं व्यासप्रसाश्रुतवानेतन् गुह्यम् अहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं राजन् संस्मृत्य संवादमिमम् अद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपम् अत्यद्भुतं हरेः विस्मयो हे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयोर्भूतेर्ध्रुवानेतेर्मतिर्मम ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः हरिः ओं तत्सत् भीमस्यापि रणभङ्गो मुनेरपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषो न विद्यते ॐ श्रीगुरुकृष्णार्पणमस्तु शान्तिः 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 ओम्।